श्रीगुरुभ्यो नमः। हरिः ओम्। इच्छन्ति त्वा सौम्यासः सखाय शृण्वन्तु सोमन्धातिप्रियांसि तितिक्षन्ते अभिषस्त्यञ्जनानामिन्द्रत्वदा कश्चन हि प्राकेतः न ते दूरे पारमा चिद्रजां स्यात् प्रयाः हरिवो हरिभ्यां स्थिराय वृष्णे सवानाकृते मा युक्ताग्रावानः समिधाने अग्नौ इन्द्रस्य शिप्रो मघवातरुत्रो महाव्रातस्तविकोर्मरघावान् यदुग्रो दाबा आदितो मर्त्ये शुक्वा अत्याते वृषभवीर्यानि त्वं हिष्माच्छावगन्नच्योतान्येको वृत्राचरास जिघ्नामानः तवद्यावा पृथिवी पर्वतासोऽनुव्रता गणमीते वतस्थुः उताभाये पुरोहोतश्रवो भिरेको दृढमावदो वृत्रः सन् मे चीदन्द्ररो दासी अपारे यत्सङ्गृह्णामागवन् काशिरित्ते प्रसूता इन्द्रप्रवता हरिभ्यां प्रते वज्रः प्रमणन्ने एतशत्रून् जहि प्रातीचो आनोचः परा आचो विश्वं सत्यं कृणुः विष्टमस्तु यस्मेधायुरुदाधामर्त्यागा भक्तं यद्भजते गेह्या अंसः भद्राता इन्द्रसमुतिर्घृताची सहस्रादाना पुरोहोतरातिः सहदानं पुरोहोत क्षीयन्तामहस्तमिन्द्रसम्पे नक्कुनारुम् अभिवृत्रं वर्धमानं पियारुमपादामिन्द्रतवसा जगन्थ निसा मनामे शरामिन्द्रभूमिं महिमापारां तवासे महिमापारां सदाने ससन्थ महिमापारां सवाने ससन्थ निशा मनामे शरामिन्द्रभूमिं महिमापारां सदाने ससन्थ निशा मनामे शरामिन्द्रभूमिं महिमापारां सदाने सत्थ अस्तभ्नाद्यां वृषभो अन्तरिक्षमर्षन्त्वापस्त्वयेह प्रसूताः अलातृणो वलमिन्द्रव्रजोगोः पुराहन्तोर्भयामानो व्यार सुगान् पथो अलातृणो वल इन्द्रव्रजोगोः पुराहन्तोर्भयामानो व्यार सुगान् पथो आकृणो निरजेगाः प्रावन्वानेभिः पुरुहूतं धमन्तेः एको द्वेव सोमते समेचे इन्द्र आपप्रो पृथिवीमुतद्याम् उतान्तरिक्षादभिनः समेक इशोरथे सयुजशोरवाजान् दिशः सूर्यो न मेनाति प्रतिष्ठा दिवे दिवे हर्यश्वप्रसूताः संयदानलध्वा न आदिदश्वैर्विमोचानं गृणुते तत्तस्य दिदृक्षन्द उषसो गामन्नक्तोर्विवस्वत्यामहे चित्रमणि एकं विश्वे जानन्ति महेनागदा गादिन्द्रसकरमसुकृता पुरोणे महिज्योतिर्निहेतं वक्षणा स्वामापक्वञ्चारति बिभ्राति गौः विश्वं स्वात्मसम्भृतमुश्रिया आयायत्सेमिन्द्रो अदाधाद्भोजानाय इन्द्रदृह्यागामकोशा भुवन्यज्ञाय शिक्षगृणते सखिभ्यः दुर्मायवो दुरेवामृत्या आसो निषङ्गिनो रिपवो हन्त्वा सः सङ्घोषण्वेव मैरमित्रैर्जहेन्ये अश्वशनन्तपिष्ठां वृष्टे मुदस्ताब्दिरोदासः सुदहिरक्षो मघवन् रन्धगस्व उद्वृहरक्षसहमो ओलमिन्द्रवृष्टा मध्यं प्रत्यग्रं शनेः आकेवा तस्सललोकं चकर्थब्रह्मद्विषेतपोषं हेतमस्य स्वस्तगे वाजभिष्टप्रणेतस्सयन्महेरिषा आसत्से पूर्वेः रागोवन्तारो बृहतस्य आमास्मे अस्तभगा इन्द्रप्रजावान् आनो भरभगामिन्द्रद्युमन्तं निते देष्णस्य धीमहि प्ररेके ऊर्व एव पप्रथे कामो अस्मे तमा प्रणवसुपते वसोनाम् इमं कामं मन्दयागोभिश्वैश्चन्द्रवाताराधा सा पप्रथश्च स्वर्यवो मतिभिस्तुभ्यं विप्रा इन्द्रागवाः खुशिकासो अक्रन् आनो गोत्रादृद्रिः गोपदेगा समस्मभ्यं सनयो यन्तुवाजाः दिवक्षासि वृषभसत्यशुष्मोऽस्मभ्यं सुमाघवन् बोधिगोदाः शृणं होवेम मघवानमिन्द्रामस्मिन् भरे नृतामम्बाजासातो शृण्वन्तामुग्रमूतये समत्सुघ्नन्तं वृत्राणि सञ्जितं धनानां शासद्वह्निरदुहितरुणप्त्यङ्गाद्विद्वाङ्घृतस्य सपर्यन् पितागत्रादुहितस्येकामृञ्जन् संषग्मे न मनासात धन्वे न जामयेतान् वो ऋक्थमारैक्षकारगर्भं स नितुर्निधानं यदि
मातरो जनयन्तवह्ने मन्यः कर्ता सुकृतो अरण्यरन्धन् अग्निरजज्ञे जुह्वा आरेजामानो महस्पुत्राङ्गारषस्य प्रयक्षे महान् गर्भो मह्या जातमेषा महे प्रवृद्धर्यश्वस्य यज्ञैः अभिजयित्रे रसचन्दस्पृधानं महे ज्योतिस्तमासो निराजानन् तञ्जानतेः प्रत्युदागन्नुषासः पतिरगवामभवदेकइन्द्राः वीलौ सतीरभिधीरा अतृन्दन् प्राचाहिन् वन्मनासा सप्तविप्राः विश्वामविन्दन् पथ्या अमृतस्य प्रदानन्यत्ता नमसा विवेश विदद्यदे सरमा रुग्णमद्रेर्महिपातुः पूर्व्यं सद्रक्कः अग्रन्नगत्सुबध्यक्षारा नामच्छारवं प्रथमाजानतीगात् अगच्छद विप्रातमस्सखीयन्नसो ओदगत्सुकृते गर्भमद्रेः शशानमर्यो विवाभरमखस्यन्नथा भवदङ्गीरा सद्यो अर्चन् सतस्सातः प्रतिमानं पुरोभोर्विश्वा वेदजने माहन्धृष्णं प्रणो दिवः पादवीर्गव्युरर्चन् सुखासकेङ्ग्रमुञ्चन्निरावद्यात् निगौ व्यतामनासासेदुरर्कैः क्रन्वानासोऽमृतत्वाय गातुम् इदञ्चिन्नसुदानं भूर्येषाय्येन मासाङ्गशीषा सन्दृतेन सम्पश्यामाना अमदन्नभिस्वम्पयः प्रत्नसरेतासो दुघानाः विरोधासियतपद्घोषा येषां जाते निष्ठामदा दुर्गोषो वीरान् सुजाते भ्रवृत्रः सेदो हव्यैर्दुश्रिया असृजदिन्द्रो अर्कैः रोचस्मे घृतवद्भरं ते मधुस्वाद्नातु दुहेजेन्यागौः पित्रे चक्रसदानं समस्मे मेहतृषे मत्स्वकृतो विहेख्यन् विष्कम्भ्रन्तस्कम्भानेनाजनित्री आसीन ऊर्ध्वं राभसं विमिन्वन् महीयदे धिषणा शिष्णथेदात् सद्यो वृथं विभ्वा अम्रोदस्योः गिरोगस्मिन्ननवद्याः सा मेचेर्विश्वागन् आगतवीशीर्णुत्ताः मह्याते सख्यं वश्मिशक्तिरावृत्रग्ने निगतो गन्ति पूर्वेः महेस्तोत्रमवागन्मसौरेरस्माकं सुमाघवन् बोधिगोपाः महिक्षेत्रं पुरुश्चन्द्रं वे विद्वानादित्सखिभ्यश्च रथं समेरत इन्द्रोन्द्रभीरजनद्येद्यानः साकं सौर्यामशसं गातुमग्निम् अपश्चीदेशविभ्वो ओदमो नाः प्रसिद्धीचेरसृजद्विश्वश्चन्द्राः मध्वः पुनानाः कविभिः पवित्रैर्दुभिर्हिन्वन्त्यक्तभिर्दनुत्रेः अनो कृष्णे वसोधुते जिहाते उभे सौर्यसमह्मनागजत्रे परिगत्ते महिमानं सचध्ये सखाय इन्द्रकाम्यार्जिप्याः पदर्भववृत्रहंसोन्दृतानाङ्गिरां विश्वागिरवृषभो वायोदाः आनो गहे सख्येभिः शिवेभिर्महान् महेभिरोतिभिः सरण्यन् तमङ्गिरस्वन्नमासा सपरयन्नव्यं कृणोम्य सन्न्यासे पुराजां द्रुहो वियाह्य बहुला अदेवी स्वश्चनो मघवन् सातयेधाः मिहः पावकाः प्रताता भुवन् स्वस्ति नः प्रप्रेः पारमासाम् इन्द्रत्वं राथिरुः पाहि नो ऋषो मक्षो कृणिः गोजितो नः अदेदिष्टवृत्रः गोपातिरिगा अन्तः कृष्णाङ्गारुषैर्धामाभिर्गात् प्रसोन्द्रता दिशमानऋतेन दुरश्च विश्वा अवृणोदपस्वाः शृणं होवेम मघवानमिन्द्रामस्मिन् भरेन्द्रतामम्बाजासातो षण्वन्तामुग्रमोतिगे समत्सुघ्नन्तं वृत्राणि सञ्जितन्थनानाम् इन्द्रसोमं सोमपते पिबेमं माध्यं दिनं सवानञ्चारुगत्ते पप्रोच्छाशप्रेमघवन्द्रदेशन् विमुच्या हरे इह मादयस्व गवाशरं मन्थिनामिन्द्रशुक्रं पिबा सोमं मृडिमाते मदाय ब्रह्मकृता मारुतेन गणेन सदोषा रुद्रैस्त्रिपदा व्रीडस्व एते शुष्मय्येत वेशीमवर्धन्नर्चं तगेन्द्रमरुतस्त ओजाः माध्यं दिने सवाने वज्रहस्ति पिबा रुद्रेभिः सगानस्य क्षिप्रा तगिन्वस्य मधो मद्विप्रगेन्द्रस्य शर्धो मरुतो य आसन् एभरवृत्रस्य एषतो विवेदा मर्मणो मन्यामानस्य मर्म मनुष्वदं द्रसवानञ्जुषाणः पिबा सोमं शश्वाते वीर्याय स आवावृत्सहर्यश्वयज्ञैः सारण्यभिरपो अर्णाससृषे त्वमपो गद्धा वृत्रञ्जा खण्वाङ् अत्याङ्गवप्रासृजः सर्तवाजौ शयानमिन्द्रचरातावधेनावव्रिवां सम्परि देवीरदेवं यजामगिन्नमासा वृद्धमिन्द्रं बृहन्तामृष्वमजर्युवानं यस्य प्रिये ममतुर्यज्ञियस नरोदासी महिमानं ममाते इन्द्रस्य करमसुकृता पुरो निवृतानि देवानमीनन्ति विश्वे दाधारयः पृथिवीं द्यामुते माञ्जिदानसूर्यामशसं सुदंसाः अद्रोघसत्यं तव तन्माहित्वं सद्यो यज्जातो अपि बोहसोमं नद्या वा इन्द्रतवसस्त
भोजो नाहानमासा शरदो वरन्त त्वं सद्यो अपि भोजातगिन्द्रमदा आगसोमं परमेव्यो मन् यद्धद्या वा पृथिवी आविवेशीरथा भवः पूर्व्यः कारुधायाः अहन्नहिं परिषिगा नमरणा ओजागमाणन्तु विदा चतुव्यान् नृते महित्वमनो बोधदद्यौरदन्यगास्फिग्या आक्षामवस्थाः यज्ञो हिता इन्द्रवर्धानो भूतितप्रियसुतसो ओमो मियेधाः यज्ञेन यज्ञमावयज्ञियः सन्यज्ञस्ते वज्रामहि हत्या आवत् यज्ञेनेन्द्रमवसाचक्रे अर्वागैनं सोम्नागणव्यासेववृत्यां यस्तोमेभिर्वावृधे पूर्वेभिर्गो मध्यमेभिरुतनोता विवेशगन्माधिषणा आजदानस्तवे पुरापार्यादिन्द्रमह्नाः अह्मा सोगत्रापि परद्यथा नो नावे वेगान्तामभिये हवन्ते आपोर्णो अस्य कलशस्वाहा सेक्ते वकोशं ससुचे पिबद्धि समुप्रिया आवावृत्रन्मदाय प्रदक्षिणदभिसोमा आसगेन्द्रं नत्वा गभीरः पूरुहूतसेन्दुर्नाद्रागः परिषन्तो वरन्त इत्थासकेभ्य इषतो गदेन्द्रादृढं चतुरो जोगव्यामूर्वम् शृणं हो वेम मघवानमिन्द्रामस्मिन् भरेन्द्रतामम्बाजासादौ शृण्वन्तामुग्रमूर्तये समत्सुघ्नन्तं वृत्राणि सञ्जितन्धनानां प्रपर्वातानामुशते उपस्थादश्वे इव विशीते हासामाने गावे एव शुभ्रे मातरा आरिहाने विपाच्छुदित्रीपेगासाजवेते इन्द्रे एषते प्रसवं भिक्षामाने अच्छा समुद्रं रथ्ये एव गाथः समाराने ऊर्मिभिः पिन्वामाने अन्या वा मन्यामप्येत शुभ्रे अच्छा सिन्धुं मातृता मामगा संविपाशमुर्वीं सुभगा आमगन्म वत्समेव मातरा संवृहाने सा मानय्यो निमनो सञ्चरन्ति एनावगम्पगा सा पिन्वामाना निगोनिन्देवकृतञ्चरन्तीः न वर्तावे प्रसवस्सरगा तक्तहीरविप्रो नद्यो जोहवीति रमध्वं मे वचासे सौम्यागिरतावरिरूपा मुहूर्तमेवैः प्रसिन्धुमच्छा बृहती मानीषा वस्सुरः क्वेकुशिकस्या सूनुः इन्द्रो अस्माङ्गार्दद्वज्रबाहुरपाहन् वृत्रं पार्थिन्नदीनां देवो निगत्सवितासोपानस्तस्या वगं प्रासवेगाम उर्वेः प्रवाच्यं शश्वधा वीर्या अन्तदिन्द्रस्य करमयदहिं विवृष्टत वज्रेण परिषदो जघानागन्नापोगानमिच्छमानाः एतद्वचो जरुतरमापि मृष्ठा आगत्ते घोषानुत्तारायुगानि उक्थे शोकारो प्रतेनोजसमानो निकः पुरुषत्रा नमस्ते ओषस्वासारः खारवेशनोत ययौ वो दूरादनासारथेन निशूनामद्धं भवातासु पाराधो अक्षास्सिन्धवस्रोत्याभिः आते कारोषणवामावचां स ययाथा दूरादनासारथेन नितेनं सेपि प्याने विघोषामर्या एव कन्या शश्वचैते यदङ्गत्वा भरता सन्तरे युर्गव्यङ्ग्राम इषत इन्द्राजूतः अर्षादः प्रसवस्सर्गा तक्त आवो व्रणे सुमति यज्ञियानाम् अता आर्षुर्भरता गव्यगसमभक्तविप्रसुम् अता आर्षुर्भरता अता आर्षुर्भरता गव्यवस्समभक्तविप्रसुमतन्नदीनां प्रपिन्मध्वमिषयं ते सुराधा आवक्षणाः प्रणध्वैयातशीभम् उद्वा ऊर्मिशम्या हन्त्वापो योक्त्रा आदिमुञ्चत मादुष्कृतो व्येन साग्न्योषो न माराताम् इन्द्रः पूर्भिताति रद्दासा मर्कैर्विदद्वा सुहृदगामानो विशत्रून् ब्रह्माजोतस्तन्वा वावृधानो भूरिदात्र आप्रेणद्रोदासी उभे मखस्याते तवेशास्याप्रज्योतिमयर्मिवाचाममृता आगभूषन् इन्द्रक्षतीनामासि मानुषीणां विशां देवीनामुतपोर्विगावा इन्द्रो वृत्रमावृणोच्छरदानीतिः प्रमागिनाममिनादर्पानीतिः अहन्व्यं समुषुधग्वने अश्वावृधेन आकृणोद्राम्यानाम् इन्द्रस्वर्षा जनयन्नः आनजिगायोषिग्भिः प्रताना अभिष्टिः प्रारोच गन्मना वे केतुमन्हामविन्दज्योतिर्बृहतेरणाय इन्द्रस्तुतो बर्हणा आविवेश निर्वद्दधा नो नर्या पुरूणि अचेत यद्धिया इमा चारित्रे प्रेमं वर्णामतरच्छुक्रमा आसां महो महाने पणयन्त्यस्येन्द्रस्य कर्म सुकृता पुरोणि
वृजनेन वृजनान् सम्पेपेशमागाभृदस्योऽङ्ग्रबिभोत्योजाः युधेन्द्रो मह्नावरे वश्चकार देवेभ्यः सत्पातशरुषनिप्राः विवस्वातः सदाने अस्य तानि विप्राः औक्थेभ्यः कवयो गृणन्ति सत्रासाहं वरेण्यं सहोदां सा सवां संस्वारपश्चादेवीः ससानगः पृथिवीन्द्यामुते मामिन्द्रं वदन्त्यनुधीरानासः ससानात्याङ् उत सूर्यं ससानेन्द्र ससानपुरुभोजासङ्गां हिरण्यगामुत भोगं ससानहत्तीदस्योन्प्रार्यं वर्णामावत् इन्द्र ओषाधीरसनोदः आनि वनस्पतेऽङ्ग्रसनोदन्तरिक्षं बिभेदावलन्नोर्जैव वाचोथा भवद्दमिताभिक्रातूनां शृणं होवेम मघवा आनमिन्द्रामस्मिन् भरेन्द्रतामम्बाजासातो शृण्वन्तामुग्रमूतये समत्सुघ्नन्तं वृत्राणि सञ्जितन्थनानाम् तिष्ठा हरिरथ आयुज्यमानायाहि वागिर्निगतो नो अच्छा पिबास्यन्थो अभिसृष्टो अस्मे इन्द्रस्वाहा आरिमाते मदाय उपा आजिरापूरुहूताय सत्ति हरिरथस्य धूर्ष्वायो नज्मे द्रवद्यथा सम्भृतं विश्वतश्चदुपेमं यज्ञमावाहातगिन्द्रम् उपोऽनयस्वृषानाथपुष्पोते मावत्वं वृषभस्वदावः कृसे एतामश्वावमूचे हशोनादिवे दिवे सदृशीरद्धिधानाः ब्रह्मानाते ब्रह्मयुजा गणज्मे हरिसखा आगासधमादा आशो स्थिरं रथं सुखमिन्द्रातिष्ठन् प्रदाडन् विद्वाङ्गुपागाहि समम् माते हरिवृषानावीतपृष्ठा निरेरमन्यदामानासो अन्ये अत्याया शश्वातो वयन्तेरं सुतयभिक्षणवामसोमैः तवायं सोमस्तुमे हिरवां शश्वत्तमं सुमना अस्य पाहे अस्मिन् यज्ञे बर्हिष्यानिषद्यादिधिष्वे मञ्जठर इन्दोमिन्द्र स्तीर्णन्ते बर्हिः सुतयन्द्रसोमहृता धाना अत्तावेते हरिभ्यां तदोकसे पुरुषाका आगवृष्णे मरुत्वा ते तुभ्यं म्राता हवींषि यमन्नरः पर्वतास्तुभ्यमापस्समिन्द्रगोभिर्मधूमन्तमक्रन् तस्यागत्या सुमना आर्षपाः प्रजानन् विद्वान् पथ्या अनुस्वाह यांगाभाजो मरुता इन्द्रसो मेघे त्वामवर्धन्न भावन् गणस्ते तेभिरेतं सजोषा आवावशानो ओग्नेः पेबजिह्वया सोमामिन्द्र पिबावर्धसुतवाघासुता सगिन्द्रसो मास प्रथमा उते मे यथा वेवः पूर्व्यां यांगाभाजो मरुता इन्द्रसो मेघे तामवर्धन्न भावन् गणस्ते तेभिरेतं सजोषा आवावशानो ओग्नेः पेबजिह्वया सोमामिन्द्र पिबावर्धसु इन्द्रपिबसुधिया चतुस्तस्याग्नेर्वा आपाह जिह्वया तत्र अध्वर्योर्वा प्रयातं शक्रहस्ताद्धोतुर्वा यज्ञं हविषो ओजुरस्व शृणं होवेम मघवा आनमिन्द्रामस्मिन् भरेन्द्रतामम्बाजासातो षण्वन्तामुग्रमूतये समत्सुघ्नन्तं वृत्राणि सञ्जितन्धनानाम् इमामूषु प्रभृतं सातये एधा शश्वच्छश्वदूतभिर्यादामानः सुते सोते वावृधे वृद्धाने भ्रियः कर्माभिर्महद्दस्सुश्रोतोऽभूत् इन्द्रागमध्वाः प्रतिवो विदानार्भुर्ये भृवृषा इन्द्रागसोमाः प्रतिवो विदानार्भुर्ये भृवृषा परवाविहायाः प्रयम्यमानान् प्रतिशोग्रे भागेन्द्रपिबवृषाधूतस्य वृष्णाः पिबावर्धसुतवाघासुता सगेन्द्रसोमासः प्रथमा उते मे यथा पिबः पूर्व्याङ्गिन्द्रसोमा अङ्गे वापाहिपन्यो अद्यानवीयान् महाङ्गमत्रो वृजने विरप्स्यो उग्रं शवः पत्यते धृष्णोजाः नाः विव्याच पृथिवी च नैनयत्सोमा सोहर्यश्वमुवन्दन् महाङ्गुग्रो वावृधे वीर्यागसमाचक्रे वृषभः काव्येन इन्द्रो भगो वाजदा अस्य गावः प्रजा आगन्ते दक्षिणा अस्य पूर्वेः प्रयत्सिन्धावः प्रसवे यथा गण्णापः समुद्रं रथे एव जग्मुः अतश्चिदन्द्रसदा सोवरे यानदीं सोमः प्रणते दुग्धो अंशः समुद्रेण सिन्धावो यादामाना इन्द्रा आगसोमं सुशोतं भरन्तः अंशन्दो हन्ति हस्तिनो भरित्रैर्मध्वः प्रणन्ति धारागा पवित्रेः हृदा एव कक्षयः सोमधानाः समे विव्याचसवाना पुरोणि अन्नागदेन्द्रः प्रथमा व्याशा वृत्रञ्जा घण्वाङ् आवृणीतु सोमम् आतो भारमाके तत्परिष्ठाद्विद्माहि तावसोपतिं वसो नाम् इन्द्रयते माहेणं दत्रमस्त्यस्मभ्यन्तद्धर्यश्वप्रगन्धि अस्मे प्रगन्धिमगवनृते षण्निन्द्रा रागो विश्ववारस्य भूरेः अस्मे शतं शरदो जीवसे एधा अस्मे वीराञ्छश्वातिगिन्द्रशिप्रन् शृणं होवेम मघवा आनमिन्द्रामस्मिन् भरेन्द्रतामम्बाजासातो
शृण्वन्तामुग्रमूतगे समत्सुघ्नन्तं वृत्राणि सञ्जितन्थनानां वार्त्राहत्यागशवासे प्रतनाशाह्यागच इन्द्रत्तावर्तगामसे अर्वाचीनं सुते मना उत चक्षुशतक्रतो इन्द्रा कृण्वन्तो वाघताः नामानि ते शतक्रतो विश्वाभिरगीर्भिरेमहे इन्द्राभिमातिशाह्ये पुरुष्टुतस्य धामाभिषते नामः गामसे इन्द्रस्य चरुषणे धृताः इन्द्रं वृत्रागहन्ता वे पुरोहोतमबब्रवे भरे एष वाजासातगे वाजे एषा सहरभावत्वा मे महेशतक्रतो इन्द्रावृत्राय हन्तावे द्युम्नेशो प्रतनाज्ये पृत्सुतोर्षवत्सु च इन्द्रसाक्ष्वाभिमादिशो शुष्मिन्तामन्न ऊतगे द्युम्निनं पाहजाग्रेवम् इन्द्रसामं शतक्रतो इन्द्रियाणि शतक्रतो गाते जने एष पञ्चसो इन्द्रतानीथ आवृहणे अगन्निन्द्रश्रवो बृहद्युम्नन्दाधिश्वदुष्टरम् उत्ते शुष्मन्तिरामसे अर्वावतो न आगह्यथो शक्रपरावताः उलोकोऽगस्ते अद्रव इन्द्रे हतत आगाहि अभिदष्टे वदीधिगामनीषामत्यो न वाजे सुधुरोजिहानः अभिप्रियानम्बरमृषत्परानि कवीङ्गृच्छामि सन्दृशे सुमेधाः इनोतपृच्छदनी मा कवीनां मा नो धृतः सुकृतस्तक्षतद्यां मा ओते प्रण्यो ओवर्धा मा नामनो वाता अधुनुधर्मा निग्मन् निशीमितत्र गुह्यादधान उत क्षत्रागरोदासी समञ्जन् सम्मात्राभिर्ममिरेगे मुरुर्वे अन्तर्महे समृते धागासेधुः आतिष्ठं तं परिविश्वे भूषञ्चिगोपसानश्चरतिस्वरोचिः महत्ताद्वृष्णो असुरस्य नामा विश्वरूपो अमृतानतस्थौ असोतपूर्वो वृषभोज्जागानिमः अस्य शरुधः सन्ति पूर्वीः दिवो नपाता वदथस्य देभिः क्षत्रं राजाना प्रतिवो ददाथे त्रीणि राजाना वदथे पुरो न परिविश्वान् भूषतः सदांसि अपश्यमत्र मनसा जगन्वान् वृते गन्धर्वाङ्गपि वायुकेशान् तदन्वस्य वृषभस्याधेनोरानामाभिरममेरेसम्यङ्गोः अन्यदन्यदसूर्या अंवसा नानि मागनो ममेरे रूपमस्मिन् तदन्वस्वतर्णकर्मे हिरण्यगे मम तेयामशिश्रेत् आसुष्टुतेरोदासी विश्वमिन्वे अपि विघोषाजनीमानि वव्रे एवं प्रत्नस्या साधुथो मोहोगद्देवी स्वस्तिः परेण स्यातं गोपाजिह्वस्य तस्थुषो विरोपा विश्वे पश्यन्ति मागिनः कृतानि शृणुं हो वे मम घवानमिन्द्रामस्मिन् भरेन्द्रतामम्बाजासातो षण्वन्तामुग्रमूतिगे समत्सुघ्नन्तं वृत्राणि सञ्जितन्धनानाम् इन्द्रं मतर्हृदा आवच्यमाना चापतिं स्तोमातष्टाजिगाते या जाग्रवर्वदथे एषस्य मानेन्द्रिगत्ते जागाते विद्युतस्य दिवश्चिदा पूर्व्या जागामाना विजाग्रवर्वदथे एषस्य माना भद्रावस्त्रान्यर्जोणावसा नासेगमस्मे सा न जापेत्र्याधीः यमाचिदत्रागमसूरासूतजिह्वाया अग्रं पदता ह्यस्थात् वपोंषि जाता मिथुना सा चेतेत मोहनातपोषो बुध्नयेषा नकेरेषा तपोषो बुध्नयेता नकेरेषा निन्दितामर्त्ये एषिगे अस्माकं पितरोगोषु योधाः इन्द्रायेषान्द्रंहिता माहि नकेरेषा निन्दितामर्त्ये एषिगे अस्माकं पितरोगोषु योधाः इन्द्रा एषान्द्रंहिता माहेना वाडद्गोत्राणि ससृते दंसनावान् सखा आहगत्र सखेभिर्नवग्वैरभिग्वा सत्ताभिर्गा नकेरेषा निन्दितामर्त्ये एषिगे इन्द्रा एषा सखा आहगत्र सखेभिर्नवग्वैरभिग्वा सत्त्वाभिर्गा अनुग्मन् सत्यं तदिन्द्रो दशभिर्दशग्वे सूर्यं विवेततमासिक्षियन्तम् इन्द्रो मधुसम्भृतमुश्रियागां पद्वद्देवेदशभवन्नमेगोः गुहाहितं गुह्यं गोलमप्सु हस्ते दधे दक्षिणे दक्षिणावान् ज्योतिर्वृणीततमासो विदाडन्नारे स्यामधुरितादभिके इमागिरस्वमपा सोमवर्धजुषस्वेन्द्रपुरतमस्य कारोः भूरि चिद्धितो तुतो भूरि
इन्द्रमधुसम्भृतमुश्रिया आगां पद्दद्देवेदशभवन्नमेघोः गुहा आहितं गुह्यं गोलमप्सु हस्ते दधे दक्षिणे दक्षिणावान् ज्योतिर्वृणे ततमासो विदाडन्नारे स्यामुदुरितादभीके हिमागिरः सोमपा सोमवर्धजुषस्वेन्द्रपुरतमस्य कारोः ज्योतिर्यज्ञागरो दासी अनुष्यादारे स्यामधुरितस्य भूरेः भूरे चिद्धितो तुजोमर्त्यस्य सुपारासो वसवो बर्हणावत् शृणुं हो वेम मघवानमिन्द्रामस्मिन् भरेन्द्रतामम्बाजा सातौ शृण्वन्तामुग्रमूर्तये समत्सुघ्नन्तं वृत्राणि सञ्जितन्थनानाम् इन्द्रत्वा वृषभं वयम् हरिः ओम्।